नमस्काराः सुहृदाः सिद्धान्तकौमुद्याः वादिप्रकरणस्य सप्ताधिकशततमे पाठे अत्र भवतां समेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे अचिकमत इति रूपसिद्धि प्रसंगे णेरण्णिति इति सूत्रं व्याख्याय तत्र उपस्थितं वार्तिकं ण्यल्लोपावियं यण गुणवृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन इति उदाहृतम्। वार्तिकस्य अर्थस्तु कृतः। णिलोपः पूर्व विप्रतिषेधेन परान् अपि इयं यण गुण वृद्धि दीर्घान् एतान् पंचापि विधीन् बाधते। अनेन वार्तिकेन अल्लोप विषये इदं ज्ञातव्यं यत् अल्लोप विषये यङः प्राप्तिर्नास्ति, यणः प्राप्तिः नास्ति। यतोहि तत्र अल्लोप विषये अकारो भवति, अकारस्य इयं यणौ न भवतः। इकारस्य यण् इकारोकारयोः इयं भवति। एवं गुणः अपि न प्राप्नोति। गुणः भवति इगन्तस्य अङ्गस्य, अकारस्य न। वृद्धिः प्राप्नोति। अचोयणीति इति सूत्रेण अकारस्य वृद्धिः आकारः प्राप्नोति, किंच दीर्घः प्राप्नोति अकृत् सार्वधातुकयोर् दीर्घः इत्यनेन। अतः अल्लोपः पूर्व विप्रतिषेधेन वृद्धि दीर्घौ विधि बाधते। णिलोपः सर्वान् अपि पंचविधीन् बाधते। अल्लोपस्तु स्वविषये प्राप्तौ द्वौ विधि वृद्धि दीर्घौ बाधते। इदानीं णिलोपस्य बाध विषये उदाहरणानि वक्तव्यानि। कुत्र णिलोपः पूर्व विप्रतिषेधेन इयङं बाधते, कुत्र यणं बाधते, कुत्र गुणं बाधते, कुत्र वृद्धिं बाधते, कुत्र दीर्घं बाधते। उदाहरणं तु दातव्यं, तेन विषयः स्पष्टः भविष्यति। उदाहृतम् अपि ग्रन्थकारेण। मध्ये काचन पंक्तिरस्ति, तां पंक्तिं पश्चात् व्याख्यास्यामः। पूर्वम् उदाहरणानि द्रष्टव्यानि। कानि सन्ति उदाहरणानि? ग्रन्थकारेण उक्तम् इयङ् अत तक्षत। इयङः उदाहरणम् अस्ति। यत्र णिलोपः पूर्व विप्रतिषेधेन इयङं बाधते तद उदाहरणम् अस्ति अत तक्षत। तक्ष धातुः अस्ति। तक्षु तनुकरणे, तक्ष त्वचने, त्वचनं संवरणं, त्वचो ग्रहणं वा इति मूले ग्रन्थकारेण व्याख्यातम्। तस्मात् धातोः प्रेरणायां णिचि तक्षि इति णिजन्तो धातुर्भवति। तस्मात् णिजन्तात् तक्षि इति धातोः लुङि अडागमे लुङः स्थाने प्रथम पुरुषैकवचने परस्मैपदे तिपि च्लिं बाधित्वा अणिश्रीदृश्रुभ्यः कर्तरि चङ् इति चङि अ तक्ष इ अ ति
ते हि इकार लोपे अतक्ष इ अ त इति भवति। तत्र चङि इति धातोर्द्वित्वे अभ्यास कार्ये अततक्ष इति भवति। अततक्ष इ अ त। अत्र तक्षि इति यः इकारः तस्य इकारस्य अणेः इकारस्य अणेरनिटि इति सूत्रेण अनिदादौ आर्धातुके चङि परे लोपः अपि प्राप्तः। किंच अचिष्णु धातु भ्रुवां योरि मुमगौ इति सूत्रेण इकारस्य इयं आदेशः अपि प्राप्तः। अत्र संयोग पूर्वकत्वात् इकारस्य यण न प्राप्नोति। श इति ककार शकारयोः संयोगः वर्तते, अतः इयं प्राप्नोति। तत्र यदि परत्वात् णिलोपं बाधित्वा इयं आदेशः स्यात् तर्हि अततक्षत इति रूपं न सिद्ध्येत्। अतः वार्तिकेन अनेन परम अपि इयं आदेशं बाधित्वा अणिलोपो विधीयते। अणल्लोपावियं यण गुण प्रति दीर्घेभ्यः पूर्व विप्रतिषेधे। अनेन वार्तिकेन इयं आदेशं बाधित्वा अणिलोपे कृते वर्ण सम्मेलने रूपं सिद्ध्यति अततक्षत। इदम् उदाहरणम् इयं आदेशस्य। एवमेव यणः उदाहरणं यण आटिटत्। आटिटत् इति रूपं वर्तते। अत्र यणादेशं बाधित्वा निलोपो भवति। अट धातुः वर्तते अटपट गतौ, तस्मात् अट धातोः प्रेरणायां णिचि तस्मिन् परे उपधा वृद्धौ अकारस्य आकारे अत उपधायाः आटि इति णिजन्तो धातुर्भवति। तस्मात् आटि इति णिजन्तात् धातोः लुङि अडागमं बाधित्वा आडागमे लुङः स्थाने प्रथम पुरुषैक वचने तिवादेशे चलौ चलेः स्थाने अणिश्रेदृश्रुभ्यः कर्तरि चङ इति ण्यन्तत्वात् चङि आ आटि अ ति ते इकार लोपे आ आटि अ त। अजादिर् द्वितीयस्य इति नियमात् अजादिरयं धातुः। अत्र अतः द्वितीयस्य ति इति शब्दस्य एकाचः द्वित्वं भवति। चङि इति सूत्रेण वक्ष्यमाणम् अस्ति सूत्रम्। ति शब्दस्य द्वित्वे आ टि ति अ त इति रूपं जातम्। अत्र उत्तरखण्डे यः ति शब्दः तस्य यः अवयवः इकारः सः णिः वर्तते। तस्य णेरनिटि इत्यनेन अनिदादौ आर्धातुके चङि परे लोपः प्राप्तः। किंच इकारस्य एरनेकाचो संयोग पूर्वस्य इति सूत्रेण यण प्राप्तः। यतो हि अत्र इकारः संयोग पूर्वो नास्ति, अतः इयं आदेशं बाधित्वा अत्र यण प्राप्नोति। तत्र यदि परत्वात् यणादेशः स्यात् तर्हि आटिटत् इति रूपं न सिद्ध्येत्। अतः वार्तिकारेण वार्तिकं कृतं ण्यल्लोपावियं यण गुण वृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन इति अनेन वार्तिकेन परम अपि यणादेशं बाधित्वा पूर्व विप्रतिषेधेन णिलोपे कृते आटि ट अ त सम्मेलने आटिटत् इति रूपं सिद्ध्यति। आटः आडागमस्य आकारस्य धातोश्च आकारस्य उभयोः आटश्च इति वृद्धौ एकः आकारो भवति। आटिटत् इति उदाहरणम् अस्ति यत्र यणं बाधित्वा णिलोपो भवति। वार्तिकस्य द्वितीयम् इदम् उदाहरणम्। एवमेव गुणं बाधित्वा णिलोपो भवति। तस्य उदाहरणम् उच्यते गुणः कारण। कारण त्रिधातोर्निचि कारि इति णिजन्तो धातुर्भवति। तस्मात् कारि धातोः अण्या-सश्रन्थो युच् इति सूत्रेण स्त्रियाम् इत्यधिकारे वर्तमानेन सूत्रेण
युच् प्रत्ययो भवति। चकारस्य इति संज्ञायां लोपे यु इत्यस्य युवोरणाको इति अनादेशे कारी अन इत्यत्र कारी इति यः अणेः इकारः तस्य अणेरनिति इति सूत्रेण लोपः प्राप्तः। किंच अन इति आर्धातुके प्रत्यये कारी इति इगन्तस्य अङ्गस्य सार्वधातुकार्धधातुकयोः इति गुणः अपि प्राप्तः। तत्र निलोपं बाधित्वा परत्वात् गुणः प्राप्तः। गुणे कृते कारणा इति रूपस्य सिद्धिः न स्यात्। अतः नेल्लोपावियङ् गुणवृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन इति वार्तिकेन किं क्रियते? परम अपि गुणं बाधित्वा निलोपः क्रियते। निलोपे कृते कार अन सम्मेलने कार अन नकारस्य अट्कुबाङ् इति णत्वे कारण स्त्रीत्व विवक्षायां तापि कारणा इति रूपं सिद्धं भवति। गुणस्य इदम् उदाहरणम्। एवं वृद्धेः उदाहरणं वर्तते कारकः। ण्यन्तात् कारी धातोः अणुल् त्रिचौ इति अणुलि अनुबन्धलोपे वु शब्दस्य स्थाने युवोरणाकौ इति सूत्रेण अकादेशे कारी अक इत्यत्र णुलः अणित्वात् कारी इति धातोः इकारस्य अचो इणिति इति वृद्धिः प्राप्ता। किंच णेरनिति इति अनिदादौ आर्धातुके अके परे निलोपः अपि प्राप्तः। तत्र निलोपं बाधित्वा परत्वात् यदि वृद्धिः स्यात् तर्हि कारकः इति रूपस्य सिद्धिः न स्यात्। अतः इष्ट सिद्ध्यर्थं वार्तिककारेण नेल्लोपावियं यण गुण वृद्धि दीर्घेभ्यः पूर्व प्रतिषेधेन इति वार्तिकेन पराम अपि वृद्धिं बाधित्वा निलोपः कृतः। निलोपे कृते कारक सम्मेलने कारक सौ कारकः इति रूपं सिद्ध्यति। अत्र वृद्धिं बाधित्वा निलोपः। दीर्घस्य उदाहरणं वर्तते कार्यते। अत्रापि णियन्तात् कारी इति धातोः कर्मणि लकारः अस्ति। लट् लकारः कर्मणि अस्ति। लकारः कर्तरि कर्मणि भावे च भवन्ति। अत्र कर्मणि लकारः अस्ति। लस्य स्थाने प्रथम पुरुषैकवचने आत्मने पदे तादेशे कारी त सार्वधातुके यक् इति भावकर्मणोः यक् प्रत्ययो भवति। यकी ककारस्य संज्ञायां लोपे य इति अवशिष्यते। कारी य त प्रत्ययस्य तेः एत्वे कारी य ते। कारी य ते इत्यत्र णेरनिति इति सूत्रेण अनिदादौ आर्धातुके यकि परे णेः लोपः अपि प्राप्तः। किंच अकृत् सार्वधातुकयोर् दीर्घः इति सूत्रेण कृत् सार्वधातुक भिन्न यकारादौ प्रत्यये यकि परे कारी इति अंगस्य दीर्घः अपि प्राप्तः। तत्र यदि परत्वात् णिलोपं बाधित्वा दीर्घः स्यात् तर्हि कार्यते इति रूपम् इष्टं न सिद्ध्येत्। अतः परम अपि दीर्घं बाधित्वा णिलोपार्थम् इदं वार्तिकं कृतं। नेल्लोपावियं यण गुणवृद्धि दीर्घेभ्यः पूर्व विप्रतिषेधेन इति। अनेन वार्तिकेन दीर्घं बाधित्वा णिलोपो भवति। णिलोपे कृते कार्यते सम्मेलने कार्यते इति रूपं सिद्ध्यति। एतानि सर्वाणि उदाहरणानि ग्रन्थकारेण स्वयमेव प्रदत्तानि। अत्र अग्रे अयं प्रश्नः उपतिष्ठते यत् अस्य वार्तिकस्य का आवश्यकता। यतोहि अत तक्षत इत्यादिषु उक्तेषु उदाहरणेषु यदि सर्वत्र परत्वात् णिलोपं बाधित्वा
इयं आदयः एव आदेशाः स्युः क्वचित् इयं स्यात् क्वचित् यणादेशः स्यात् क्वचित् गुणः क्वचित् वृद्धिः क्वचित् च दीर्घः स्यात् तर्हि णेरनिति इति सूत्रस्य तु क्वापि अवकाशो न लभ्येत अस्य सूत्रस्य प्रवृत्तिः कुत्र स्यात् न कुत्रापि इडादौ तु अस्य प्रवृत्तिरस्त्येव न अनिति इत्युक्ते अनिदादौ आर्धातुके प्रवृत्तिर्भवति तत्रापि अनिदादौ आर्धातुके परे यदि निलोपं बाधित्वा अत तक्षत इत्यादौ इयं भवति आटिटत इत्यादौ यण भवति कारणा इत्यादौ गुणो भवति कारकः इत्यादौ वृद्धिर्भवति कार्यते इत्यादौ च यदि दीर्घः स्यात् तर्हि इदं सूत्रं तु क्वापि न प्रवर्तेत अस्य सूत्रस्य प्रवृत्तेः अवसरः एव कुत्रापि न लभ्येत तर्हि इदं सूत्रम् अनवकाशं स्यात् अनवकाशश्च विधिः अपवादो भवति अपवादश्च बलवत्तमो भवति अपवादो विधिः सर्वान् परनित्यान्तरङ्गान् विधीन् बाधते इति अपवादत्वादेव अस्य बाधकत्वं सिद्धम् निलोपः अपवादत्वात् इयङादीन् सर्वान् विधीन् बाधते अतः वार्तिकस्य का आवश्यकता यद्यपि इयङादयः विधयः पराः सन्ति तथापि परान् अपि तान् विधीन् बाधित्वा अयम् अपवादः निलोपः प्रवर्तते एव अतः वार्तिकं किमर्थम् इति प्रश्नः समुदेति तस्य प्रश्नस्य उत्तरं वक्तव्यं स्वयं ग्रन्थकारेण उत्तरम् अभिहितम् णिलोपस्य तु पाचयतेः पाक्तिः इत्यादि क्तिजन्तम् अवकाशः इति भावः वार्तिककारस्य अयम् अभिप्रायः यत् णिलोपः निरवकाशो नास्ति सोऽपि इयङादिवत् सावकाशोऽस्ति यथा णिलोपस्य अप्राप्ति विषये इयङादयः सावकाशाः यत्र णिलोपस्य प्राप्तिः नास्ति तत्र इयङादयः पञ्चापि विधयः सावकाशाः सन्ति यथा सुधियौ सुधियः सुधिया इत्यादिषु प्रयोगेषु किं भवति तत्र तु णिलोपस्य प्राप्तिर्नास्ति णिः एव न वर्तते अतः तत्र इयङादेशो भवति यणादेशस्तु न भवति न भूसुधियोः इति निषेधात् अतः सुधि शब्दस्य ईकारस्य स्थाने अचिष्णु धातु ब्रुवां योर्युङौ इति सूत्रेण इयङादेशो भवति तत्र इयं सावकाशः एवं प्रध्यौ प्रध्यः इत्यादिषु यण सावकाशः प्रधि शब्दस्य ईकारस्य यणादेशो भवति तत्र णिलोपस्य प्राप्तिः नास्ति यतोहि परम आर्धातुकम् अपि नास्ति णिच् अपि नास्ति णेः अभावात् आर्धातुकस्य च अभावात् णिलोपस्य प्राप्ति विषयः नास्ति एवमेव कर्ता हर्ता इत्यादौ गुणो भवति तत्र णिलोपस्य प्राप्तिः नास्ति कारकः हारकः इत्यादौ क्रिधातोः हरिधातोः ण्विलि वृद्धिर्भवति तत्रापि णिलोपस्य प्राप्तिः नास्ति सुयात् यूयात् इत्यादौ सुधातोः उकारस्य रुधातोः उकारस्य युधातोः उकारस्य अकृत् सार्वधातुकयोर् दीर्घः इति दीर्घो भवति अतः एतेपि सर्वे विधयः स्वस्वविषये सावकाशाः यत्र णिलोपस्य प्राप्तिः नास्ति एवं णिलोपः अपि तत्र सावकाशः यत्र इयङादीनां प्राप्तिर्नास्ति कुत्र उक्तं तिजन्तम् अवकाशः पाक्ति पच धातोः णिचि पाचि इति णिजन्तो धातुः जायते
तस्मात् पाचि धातोः स्त्रियां क्तिन् इति सूत्रेण क्तिन् वा क्रियताम् अथवा अत्र क्तियन्तम् इति उक्तमस्ति। अतः क्तिच् क्तौ च संज्ञायाम् स्त्रियाम् इत्यधिकारे एव वर्तते इदमपि क्तिच् क्तौ च संज्ञायाम् इति सूत्रेण क्तिच् प्रत्ययो भवति। क्तिन् वा स्यात् क्तिच् वा स्यात् उभयत्र अनुबन्धलोपे ति इति शिष्यते। तर्हि किं रूपं जातं? पाचि ति। पाचि ति अत्र तु इयङादीनां प्राप्तिर्नास्ति। ति प्रत्ययस्य अत्र इडागमोऽपि न भवति। आर्धातुकस्य बलादेः इत्यनेन इडागमः प्राप्तः, तस्य निषेधो भवति। ति तु त्र त थ सि सु स र कषेषु च। तेन किं भवति? ति शब्दस्य इडागम निषेधो भवति। इडागमा भावे अत्र इयङादीनां प्राप्तिः नास्ति। अजादि प्रत्यय परत्वाभावात् न इयं प्राप्नोति न यण प्राप्नोति। किंच क्तिन् वा क्तिच् वा कित् वर्तते। अतः कित्वात् गुणस्य वृद्धेश्च किङिति च इति निषेधो भवति। यादि प्रत्ययाभावात् दीर्घस्यापि प्राप्तिः नास्ति। अतः इयङादीनां सर्वेषाम् अप्राप्तौ अत्र णिलोपः शावकाशः। अनिदादिः आर्धातुक प्रत्ययः कः? तिः। तस्मिन् परे पाचि इति यत् ण्यन्तं तस्य अवयवः यः णिः इकारः तस्य लोपो भवति। इकार लोपे पाचति चकारस्य कुत्वे पाक्ति इति रूपं सिद्ध्यति। पाक्तिः इदम् अस्ति शावकाशस्थलम्। अत्र अतः अत्र णिलोपः इति प्रवर्तते। तेन णिलोप विधिरपि निरवकाशो नास्ति। सोऽपि शावकाशः। यथा इङादयः शावकाशाः तथैव णिलोप विधिरपि शावकाशः। अतः परत्वात् णिलोपं बाधित्वा इयङादयः स्युः। अतः तान् इयङादीन् विधीन् बाधितुम् इदं वार्तिकम् आवश्यकम् इति एतावत् स्थितम्। णिलोपस्य तु पाचयतेः पाक्तिः इत्यादि क्तियन्तम् अवकाशः। तेन णिलोप विधेः अपि सावकाशः नास्ति, निरवकाशः। अतः अपवादो न भवति। तस्मात् णिलोपं बाधित्वा परत्वात् इयङादयः प्राप्ताः भवन्ति। तान् परान् इयङादीन् बाधितुम् इदं वार्तिकम् आवश्यकम् इति स्थितम्। अग्रे उच्यते वस्तुतस्तु अनिति इति वचन सामर्थ्यात् आर्धधातुक मात्रम् अस्य विषयः। तथा च इयङादेः अपवादः एव अयम्। वस्तुतस्तु इत्यादि वाक्येन ग्रंथकारेण अस्य णिलोप विधेः अपवादत्वम् एव समर्थ्यते। वस्तुतः णेरणिति इति विधिः इयङादीनाम् अपवाद एव, अपवादत्वादेव अयं विधिः इयङादीन् सर्वान् विधीन् बाधेत। अतः इयङादि बाधनार्थम् अस्य वार्तिकस्य वस्तुतः आवश्यकता नास्ति इति पंक्तेः अस्याः आशयः। कथं? सद्यः एव तु णेरणिति इत्यस्य दत्तं शावकाशस्थलम् उदाहरणं पाक्तिः इत्यादि। तर्हि कथम् उच्यते यत् अयम् अपवाद एव इति? तत्र उक्तम् अनिति इति वचन सामर्थ्यात्। णेरनिति इति सूत्रे पदद्वयम्, णेः इति अनिति इति। यदि अस्य सूत्रस्य पाक्तिः इत्यादि स्थलम् एव अवकाशः स्यात्, प्रवृत्ति स्थलं स्यात्, तर्हि सूत्रे अनिति इति किमर्थम् उक्तम्? णेः
इत्येतावदेव एकपदं सूत्रं कर्तव्यम्। आर्धातुके इत्यस्य अधिकारः अस्ति। सूत्रस्य अर्थो भविष्यति नेर्लोपो भवति। अतो लोपः इत्यतः लोपस्य अनुवृत्त्या नेर्लोपो भवति आर्धातुके प्रत्यये परतः। आर्धातुकं प्रत्ययः अस्ति तिः तस्मिन् परे णेः इकारस्य लोपे पाक्तिः इति सिद्धम्। तो पाक्तिः इति सिद्ध्यर्थं णेरनिति इति सूत्रस्य आवश्यकता नास्ति। णेः इति एतावतैव एकपदेनैव सूत्रेण सर्वं सिद्धं स्यात्। अत्र अनिति इति किमर्थम् उक्तम्? इडादि प्रत्यय व्यावर्तनाय तु न वक्तुं शक्यते। यतो हि कारयिता हारयिता इत्यादौ इडादौ प्रत्यये कारयिष्यति हारयिष्यति इत्यादौ इडादौ आर्धातुके प्रत्यये तु निलोपं बाधित्वा गुणः स्यात्। अतः तत्रापि अस्य प्रवृत्तिर्न भवति। तदर्थम् अपि अनिति इति वचनम् आवश्यकं नास्ति। पाक्तिः इत्यत्र तु इडागमः भवति एव न, स तु अनित् एव भवति। अतः तदर्थम् अपि अनिति इत्यस्य आवश्यकता नास्ति। तर्हि अनिति इति पदं व्यर्थं संजातं। व्यर्थं सत् इदं पदं बोधयति यत् तिङन्तम् एव अस्य सूत्रस्य विषयः नास्ति, अपितु सर्वम् अपि अनिदादि आर्धातुकम् अस्य सूत्रस्य विषयः अस्ति। इदं सूत्रं सर्वत्र तत्र तत्र प्रवर्तते यत्र यत्र अनिदादि आर्धातुकं परम् अस्ति। अतः अनिदादि आर्धातुक मात्रम्, अत्र मात्र शब्दः कार्त्स्न्ये अर्थे वर्तते। अनिदादि आर्धातुक मात्रम् अर्थात् सर्वम् अपि अनिदादि आर्धातुकम् अस्य सूत्रस्य विषयः अस्ति। सर्वत्र अस्य प्रवृत्तिः अपेक्षिता वर्तते। तत्र यदि परत्वात् इयङ् आदयः स्युः तत्र सर्वत्र अस्य सूत्रस्य प्रवृत्तिः तदा न स्यात्। अतः इदं सूत्रम् अनवकाशं स्यात्। यदर्थम् इदं सूत्रं कृतम् अस्ति तत्र तत्र यदि अस्य प्रवृत्तिः न भवति तर्हि इदं सूत्रम् अनवकाशं संजातम्। अनवकाशत्वात् अयं विधिः अपवाद एव भवति। अपवादत्वादेव निलोपः इयङादीन् सर्वान् विधीन् बाधितुम् अर्हति। अतः वार्तिकस्य वस्तुतः आवश्यकता निलोपार्थं नास्ति, अस्ति अल्लोपार्थं। यतो हि अल्लोपस्तु अपवादो न भवति। यतो हि यत्र वृद्धेः प्राप्तिः नास्ति, यत्र दीर्घस्य प्राप्तिः नास्ति, तत्रापि अल्लोपो भवति। गोपायिता गोपायिष्यति इत्यादौ गोपाय ईता, अत्र गुण दीर्घस्यापि प्राप्तिः नास्ति, अत्र वृद्धेः अपि प्राप्तिः नास्ति, तत्र अल्लोपो भवति। अल्लोपः सावकाशः। अतः चिकीर्षकः इत्यत्र वृद्धिबाधनार्थं चिकीर्ष्यात् इत्यत्र दीर्घबाधनार्थं अस्य वार्तिकस्य अल्लोपार्थम् आवश्यकता वर्तते। एवं च वार्तिकव्याख्यानं संजातम्। अग्रे णौ उचङ्युपधाया ह्रस्वः इति सूत्रम् आरभ्य अन्यानि सूत्राणि व्याख्यास्यन्ते अग्रिमेषु पाठेषु। अद्य अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।